విషయం శ్వేతాక్షతలు ఉన్నాయా? శ్వేతాక్షతలు. ऋत्विक शर्मनाथयस्य सात्विक शर्मनाथयस्य सह कुटुम्बस्य हरितसगोत्रोद्भवस्य विजयलक्ष्मीनाथयस्य श्रीकान्तनाथयस्य उषानाथयस्य शङ्करप्रियानाथयस्य सीतारामनाथयस्य प्रज्ञानाथयस्य सह कुटुम्बस्य मैतासगोत्रोद्भवस्य सरिजानाथयस्य मैत्रीनाथयस्य सह कुटुम्बस्य पराशरगोत्रोद्भवस्य मिलिन्दु जोशिनाथयस्य कवितानाथयस्य अभयनाथयस्य महितानाथयस्य प्रभानाथयस्य सह कुटुम्बस्य परशलगोत्रोद्भवस्य श्रीनिवासनाथयस्य गीतानाथयस्य सन्तोषकुमारनाथयस्य मैथिलीनाथयस्य अखिलकुमारनाथयस्य सह कुटुम्बस्य विपरिशलगोत्रोद्भवस्य बांबली शर्मनाथयस्य बांबली प्रकाशनाथयस्य ललितानाथयस्य वेणुनाथयस्य वाणीनाथयस्य श्रवर्धनाथयस्य श्रव्यवानाथयस्य श्रीविभानाथयस्य सह कुटुम्बस्य भरद्वाजगोत्रोद्भवस्य वेङ्कटलक्ष्मी सूर्यप्रसादनाथयस्य माधवीनाथयस्य माधवेनाथयस्य नकुलनाथयस्य वकुलनाथयस्य सह कुटुम्बस्य पालवेलगोत्रोद्भवस्य वेङ्कटसांबशिवरावनाथयस्य लक्ष्मीनाथयस्य श्रीवैष्णवीनाथयस्य सह कुटुम्बस्य भरद्वाजगोत्रोद्भवस्य धीरजोकुमारनाथयस्य दीप्तिनाथयस्य सह कुटुम्बस्य अश्वमानस्य गोत्रोद्भवस्य काश्यपस्य गोत्रोद्भवस्य नारायणनाथयस्य भद्रवार्तनाथयस्य गौरीनाथयस्य ललितानाथयस्य सह कुटुम्बस्य कौण्डिन्यस्य गोत्रोद्भवस्य सह कुटुम्बस्य पुष्यभैनक्षत्रस्य सायकिरणनाथयस्य रोहिणीनक्षत्रस्य विजयदुर्गानाथयस्य स्वातिनक्षत्रस्य नागशेषनागश्रवेदनाथयस्य विशाखनक्षत्रस्य सायभरतनाथयस्य शलभनाथयस्य शतभिषानक्षत्रजातकस्य सायवेङ्कटसारनाथयस्य सह कुटुम्बस्य भरद्वाजगोत्रोद्भवस्य शङ्करनाथय भरद्वाजगोत्रोद्भवस्य शिवरामनाथयस्य आदिलक्ष्मीनाथयस्य कामेश्वरनाथयस्य श्वेतनाथयस्य सह कुटुम्बस्य येदुट्लगोत्रोद्भवस्य अनिल रेड्डनाथयस्य अर्जुननाथयस्य श्रीजानाथयस्य गिरिनाथयस्य रामलनाथयस्य सह कुटुम्बस्य वसुनियलगोत्रोद्भवस्य राजरेड्डनाथयस्य सरितानाथयस्य धरन्नाथयस्य दिव्यानाथयस्य सह कुटुम्बस्य भरद्वाजगोत्रोद्भवस्य रमेशकुमारनाथयस्य उषानाथयस्य धीरजकुमारनाथयस्य दीप्तिनाथयस्य श्रवणनाथयस्य लक्ष्मीषष्ठीनाथयस्य सह कुटुम्बस्य भरद्वाजगोत्रोद्भवस्य रवीन्द्रनाथयस्य शैलजानाथयस्य श्रीनिधिनाथयस्य श्रीजानाथयस्य सह कुटुम्बस्य सिद्धवानस्य गोत्रोद्भवस्य भरद्वाजगोत्रोद्भवस्य चन्द्रमौळिनाथयस्य श्रावणीनाथयस्य मल्लिकानाथयस्य सा विश्वनाथनाथयस्य दावल्यनाथयस्य निभिरानाथयस्य साई शर्मिनाथयस्य मोहननाथयस्य सह कुटुम्बस्य गुडिपालगोत्रोद्भवस्य रामलिंगारेड्डिनाथयस्य शरदारेड्डिनाथयस्य दीप्तिकारेड्डिनाथयस्य रिधिकारेड्डिनाथयस्य सह कुटुम्बस्य एर्वाकगोत्रोद्भवस्य तिरुपतिरेड्डिनाथयस्य मंजुलानाथयस्य श्रीनिधिरेड्डिनाथयस्य
श्रीशान्तरेड्डिनाथयस्य सह कुटुम्बस्य पस्पनेटिगोत्रभवस्य मल्लेशनाथयस्य ज्योतिनाथयस्य अनुषनाथयस्य सह कुटुम्बस्य नृसिंहमल्लिगोत्रभवस्य वर्णश्रीनिवासनाथयस्य सृजनानाथयस्य दुर्गानाथयस्य मनीषनाथयस्य अमनीषनाथयस्य हृदासायनाथयस्य सह कुटुम्बस्य वादलसगोत्रोद्भवस्य रविरामकृष्णशर्मनाथयस्य रमादेवीनाथयस्य साईकौशिकशर्मनाथयस्य साईकिरणनाथयस्य सह कुटुम्बस्य भरद्वाजगोत्रोद्भवस्य रेणुकाबाईनाथयस्य आनन्दसिंहनाथयस्य निहारिकानाथयस्य परिमलनाथयस्य प्रभवनाथयस्य सुरेन्द्रनाथयस्य अनितसिंहनाथयस्य सह कुटुम्बस्य बुधनोलगोत्रोद्भवस्य इन्द्ररेड्डिनाथयस्य प्रशान्तनाथयस्य साई नरसिंहरेड्डिनाथयस्य कमलाकान्तरेड्डिनाथयस्य सह कुटुम्बस्य शेषट्लगोत्रोद्भवस्य रमेशनाथयस्य सह कुटुम्बस्य परिपालगोत्रोद्भवस्य सुलेखरेड्डिनाथयस्य सुरेशरेड्डिनाथयस्य काव्यरेड्डिनाथयस्य अभिरेड्डिनाथयस्य सह कुटुम्बस्य परिपालगोत्रोद्भवस्य भानुश्रीनाथयस्य सह कुटुम्बस्य जर्पालगोत्रोद्भवस्य श्रीनिवासनाथयस्य अनिलनाथयस्य अभिनाथरेड्डिनाथयस्य देवांशनाथयस्य सह कुटुम्बस्य वार्पलगोत्रोद्भवस्य प्रवर्पलगोत्रोद्भवस्य रविरामकृष्णशर्मनाथयस्य सह कुटुम्बस्य बलशेट्टिगोत्रोद्भवस्य रेवन्तिनाथयस्य अनितानाथयस्य आराध्यनाथयस्य सह कुटुम्बस्य देशट्लगोत्रोद्भवस्य रामुलुनाथयस्य नीलावरनाथयस्य कमलानाथयस्य शङ्करनाथयस्य सागरनाथयस्य उमागौतमीनाथयस्य सह कुटुम्बस्य पराशरगोत्रोद्भवस्य मोहितज्योतिषीनाथयस्य कवितानाथयस्य सह कुटुम्बस्य सह कुटुम्बस्य मिदिनालगोत्रोद्भवस्य विनयशेखररेड्डिनाथयस्य शिरीशरेड्डिनाथयस्य आदर्शरेड्डिनाथयस्य अक्षयरेड्डिनाथयस्य सह कुटुम्बस्य अस्य जवानस्य गोत्रोद्भवस्य रुङ्गुटलगोत्रोद्भवस्य पापिरेड्डिनाथयस्य यादमनाथयस्य वेङ्कटरेड्डिनाथयस्य पल्लवीनाथयस्य जयन्तरेड्डिनाथयस्य तनिष्रेड्डिनाथयस्य सह कुटुम्बस्य मुक्कनीलगोत्रोद्भवस्य लक्ष्मीनरसिंहरेड्डिनाथयस्य पल्लवीनाथयस्य भद्रशलरेड्डिनाथयस्य साईनभिज्ञाथयस्य रामिरेड्डिनाथयस्य सह कुटुम्बस्य अपगोत्रोद्भवस्य शिवतेजगौतमनाथयस्य लक्ष्मीप्रसन्नाथयस्य सह कुटुम्बस्य अस्यतमानस्य गोत्रोद्भवस्य मुदिनालगोत्रोद्भवस्य विनयशेखररेड्डिनाथयस्य शिरीशनाथयस्य अधिरांशुरेड्डिनाथयस्य अक्षदानाथयस्य सह कुटुम्बस्य क्षेमस्थैर्य वीर्यवजमहादेश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थं श्री
शुभदेवताभ्यो नमः धनकनक वस्तुवाहन वंशाभिवृद्ध्यर्थोन्नत आयुरारोग्यदाहबलसिद्ध्यर्थोन्नत विद्या प्राप्त्यर्थोन्नत उद्योगप्राप्त्यर्थं श्री सदाशिवकाशी विश्वनाथदेवतानुग्रहप्रसाद सिद्ध्यर्थं यजमानस्य सह कुटुम्बानां समस्त शत्रुवादानिवार्यप्रसाद सिद्ध्यर्थं यजमानस्य व्यापारान् उन्नत स्थिर सिद्ध्यर्थोन्नत मम यजमानस्य पुत्रेण उन्नत उद्योगाधिकार्यबलसिद्ध्यर्थोन्नत उद्योगप्राप्त्यर्थं मम यजमानस्य पुत्रेण सरस्वती कटाक्षबलसिद्ध्यर्थं मम यजमानस्य सह कुटुम्बानां समस्त शत्रुबाधानिवार्यपरिहारसिद्ध्यर्थं काशी विश्वनाथ स्वामी देवतानुग्रहप्रसाद सिद्ध्यर्थं कार्तिक परिधन्वनहेतरस्वानुनक्तुष्पदः अथो यशस्वरस्पुनहेदं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय अग्निकालाय कालाग्निरुद्राय नीलकण्ठाय नमः नमो नमः हरिकेशाय विभूते पुष्टानामृते नमो नमः हस्ते जगदामृते नमो नमः रुद्राय दाविने क्षेत्र नमते नमः सुताय हन्त्याय नमते नमो नमः सुदक्षानमते नमो मन्त्रमाञ्चाक्षरमते नमः भवन्ते वारस्पदविधियानमते नमो नमः उच्चैर्घोषाय क्रन्दय देवते नमते नमो नमः कृत्स्नवीताय धावते सत्त्वनामते नमः नमः सहमानाय व्याधिना आव्याधिनी नामते नमो नमः ककुभाय शङ्गिने एस्तेना नामते नमो नमः ईशाङ्गिना ईश्वरस्करा नामते नमो नमः वञ्चदेवदेवञ्चदेस्तायो नामते नमो नमः निचेरवे परचरायारण्य नामते नमो नमः श्रीकाव्यभ्य जघागुं सद्भ्यामश्चदामते नमो नमः सिमद्भ्यो नक्तन्दर्भवकुन्दा नामते नमो नमः कृष्णेशने किरचरय कुलुञ्जा नामते नमो नमः ऐशमद्भ्यो धन्वभ्यष्टवो नमो नमः आतन्मानेभ्यः प्रधाने भ्यष्टवो नमो नमः आयक्षद्भ्यः भ्यष्टवो नमो नमः सिद्भ्यः विद्यद्भ्यष्टवो नमो नमः आसीनेभ्यः शयनेभ्यष्टवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यष्टवो नमो नमः तिष्ठद्भ्यः धावद्भ्यष्टवो नमो नमः सभाभ्यः सभावद्भ्यष्टवो नमो नमः अश्वेभ्यः अश्वद्भ्यष्टवो नमः नमः व्याधिनेभ्यः राधवद्भ्यष्टवो नमो नमः गणेभ्यः गणवद्भ्यष्टवो नमो नमः विरूपेभ्यः विश्वरेभ्यष्टवो नमो नमः महद्भ्यः क्षुल्लकेभ्यष्टवो नमो नमः रथेभ्यः रथेभ्यष्टवो नमो नमः रथेभ्यः रथवद्भ्यष्टवो नमो नमः सेनाभ्यः सेनानिभ्यष्टवो नमो नमः क्षत्रुभ्यः सङ्गृहीतुभ्यष्टवो नमो नमः तक्षभ्यर्धकारेभ्यष्टवो नमो नमः कुलालेभ्यः क्रमारेभ्यष्टवो नमः नमः पुन्दिष्टेभ्यः निषादेभ्यष्टवो नमो नमः ईशगभ्यः धन्वगभ्यष्टवो नमो नमः वर्गभ्यश्वरभ्यष्टवो नमो नमः अश्वभ्यश्वभ्यष्टवो नमः नमः भवाय च रुद्राय च नमः शर्वाय च वश्वदय च नमः नीलक्रियवाजुषितिगन्धाय च नमः कपर्दिरे च तगेशाय च नमः सहस्राक्षाय च शोधन्वने च नमः गिरीशाय च जयविष्टाय च नमः मीष्टुमय च जयशुमदय च नमः ह्रस्वाय च वामनाय च नमः उदय च विषयसे च नमः वृद्धाय च समृद्धने च नमः अग्र्याय च प्रथमाय च नमः आशुवेजाय च नमः शीघ्र्याय च शीभ्याय च नमः उम्न्याय च वस्मन्याय च नमः सदस्याय च दीप्याय च नमः ज्येष्ठाय निष्ठाय नमः पूर्वजाय च व्रजाय च नमः मध्यमाय च वल्भाय च नमः जघन्याय च बुद्ध्याय च नमः सभ्याय च वस्त्र्याय च नमः याम्या च क्षेम्या च नमः उर्वर्या च कल्या च नमः श्लोक्या च अवसान्या च नमः वन्या च कक्षा च नमः शवाय च प्रतिशवाय च नमः आशुषेनाय च श्रदाय नमः शूराय च विभिन्नदय च नमः वर्मिणे च वर्वथिने च नमः बिल्मिने च वचने च नमः श्रुताय च सेनाय च नमः दुम्दिभ्याय च आनन्याय च नमः सृष्टवे च मवशाय च नमः दूताय च प्रहिताय च नमः निषङ्गने च श्रीमदय च नमस्ते क्ष्णेशवेचाधिने च नमः स्वायथाय च सुधन्वने च नमः स्तुत्याय च वत्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमः अनाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमः वर्ष्याय च च नमः मेघ्याय च विद्युत्याय च नमः इद्ध्रियाय च तप्याय च नमः वात्याय च रेष्म्याय च नमः वास्तव्याय च वास्तवाय च हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः सिंहाय च वटवाय च नमः उग्राय च भीमाय च नमः अग्रहवदाय च दूरेभ्याय च नमः अङ्ग्र्याय च अनियाय च नमः मृत्याय च हरकेशेभ्यः नमस्काराः